नमस्कारः। वार्तावल्याः नूतने अस्मिन् अङ्के भवद्भ्यः सर्वेभ्यः स्वागतम्। संस्कृत्याधारितायाम् अस्याम् संस्कृतपत्रिकायाम् मत्पक्षतोऽपि भवताम् समेषाम् अभिनन्दनम्। त्वया संस्कृतपत्रिका इति अभिहितम्? आम्, अत्र कस्तावत् संशयः? परञ्च अस्माकं कार्यक्रमस्य नाम तु वार्तावली इति विद्यते। ज्योतिः, मुण्डे मुण्डे मतिर्भिन्ना, तस्मात् तदपि युक्तं, संस्कृतपत्रिका नाम अपि युक्तम्। अस्तु, अस्माकम् अद्यतनं सुभाषितमपि एतदेव बोधयति। पिण्डे पिण्डे मतिर्भिन्ना, कुण्डे कुण्डे नवम्पयः, जातौ जातौ नवाचाराः, नवा वाणी मुखे मुखे। हर मनुष्य की वैचारिक शक्ति ठीक वैसे ही भिन्न भिन्न होती है जैसे हर एक जल स्रोत के जल का स्वाद। प्रत्येक समुदाय का सांस्कृतिक व्यवहार तथा हर एक मनुष्य के मुख से निकली वाणी अलग अलग रूपों में अनुभूत होती है। Everybody is unique. No two people have the same mind. Water from no two ponds tastes alike. No two cultures have the same customs. No two people speak alike. उचितमेव उद्बोधितमत्र यत् जनानां विचाराः भवन्ति भिन्नाः भिन्नाः, अतः पूर्वं दत्तचित्तैः अस्माभिः सर्वविचाराः श्रोतव्याः। आम्, सम्प्रति च दत्तचित्ताः भवन्तः शृण्वन्तु प्रवाही वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना देशस्य सिम्नी वीरभटैः सह दीपावलीपर्व आमानितम्। हिमाचलप्रदेशस्य किन्नौरे आईटीबीपी डोगरा स्काउट इति सीमासुरक्षाबलयोः भटैः सह मेलनं विधाय तेनोक्तं यत् ओआरओपी इति एकं पदम् एकं सेवानिवृत्तिवेतनम् इत्येषा सङ्कल्पना तस्य जीवनस्य प्रमुखस्वप्नभूता, अस्याः प्रवर्तनेन च असौ सुखमनुभवति। सरदार वल्लभभाई पटेलस्य जीवनाधृता प्रदर्शन्येका प्रधानमन्त्रिणा समुद्घाटिता। तत्र सरदार पटेलेन तात्कालिक राष्ट्रान्तर्गतं कथं विविध लघुशासनानि समाहृत्य देशस्य ऐक्यं सम्पादितम् इति भव्यतया प्रदर्शितम्। तेनात्रावसरे सरदार पटेल सम्बद्धं वेब पोर्टल् इति अन्तर्जालतन्त्रं सम्मुखीकृत्य एकं भारतं श्रेष्ठं भारतम् इति योजनापि समारब्धा। अत्रैव प्रधानमन्त्रिणा दिल्ल्यां रन् फार् यूनिटी इत्येकतायै धावनम् इत्यायोजनस्य हरितध्वज प्रदर्शनेनापि शुभारम्भो विहितः। भोपाले केन्द्रीय कारातः पलायितः प्रतिबंधितस्य सिमी इति गुल्मस्य अष्टातंकिनः आरक्षिभिः प्रतिसंघर्षे व्यापादिताः। पलायनात् प्राग् एतैः प्रमुखारक्षिभटस्य हत्या विहिता। केन्द्रीय गृहमन्त्रिणा राजनाथ सिंहेन प्रकरणस्यास्य राष्ट्रियान्वीक्षण दलीयान्वीक्षणम् अनुमतम्। जम्मू काश्मीरे नियंत्रण रेखावर्ति विभिन्न क्षेत्रेषु पाकिस्तानेन भूरी गोलिकाः प्रहृताः। राजौरी सांबा रामगढ़ क्षेत्रेषु गोलिका प्रहारे अष्टसंख्याकाः मृताः। प्रबल प्रत्युत्तरं प्रददता भारतेन पाकिस्तानस्य चतुर्दश सैन्य स्थात्राणि विध्वंसितानि। पाकिस्तानेन नवदिल्ल्यां कार्यरताः स्वीयोच्चायोगस्य षड् अधिकारिणः प्रत्यावर्तिताः। पाकिस्तानोच्चायोगस्य महमूद अख्तरस्य गोप्यसूचनाप्रदानप्रकरणे निगडनानन्तरं पाकिस्तानेन पदक्षेपोऽयं विहितः। नेपालस्य राजधान्यां काठमाण्डुनगर्यां राष्ट्रपतिः प्रणव मुखर्जी गार्ड आफ् आनर् इति सैन्य मानवन्दनया सह गौरवभाजनीभूतः। देशद्वयसमितः द्विपक्षीय विषयाणां परिचर्चायाः पश्चात् राष्ट्रपतिना पावने पशुपतिनाथ मन्दिरे पूजार्चना विहिता। केन्द्रीय वित्तमन्त्रिणा वस्तुसेवाकरान्तर्गतम् एतत् सम्बद्ध परिषदोऽवधाने वस्तुसेवाकरस्य चतुस्तरीय प्रतिशतात्मकमिति विनिर्धारणविषयः उद्घुष्टः। साम्प्रतं वस्तुसेवाकरस्य प्रथमसंवर्गे पञ्चप्रतिशतात्ममितिः, द्वितीये तृतीये चतुर्थे च संवर्गे क्रमशः द्वादश अष्टादश अष्टाविंशति प्रतिशतात्मिकाः मितयः विनिर्धारिताः। उद्घोषणानुसारेण साधारणजनेभ्यः अपेक्षितेषु खाद्यान्नादि दैनन्दिनव्यवहारवस्तुषु न किञ्चित् कराधानं वर्तिष्यते। प्रसारभारत्याः कार्यवाहक प्रमुखत्वेन सुरेशचन्द्रपाण्डाः नवदिल्ल्यां पदभारं स्व्यकरोत्। पदग्रहणानन्तरम् असौ प्रसारभारत्याः विधीयमान निर्णयान् त्वरतापूर्वकं प्रवर्तयिष्यति। अमेरिकायां राष्ट्रपतिनिर्वाचनप्रचारः अन्तिमचरणे विद्यते। निर्वाचनात् पूर्वं साम्प्रतिकजनमतपरीक्षणे रिपब्लिकन् दलप्रत्याशी डोनाल्ड ट्रम्पः हिलेरी क्लिण्टनस्य प्रबलप्रतिद्वन्द्विरूपेण सम्मुखीनः। ट्रम्पेण ईमेल इति अन्तर्जालीय सन्देशप्रकरणे हिलेरी क्लिण्टनः तीक्ष्णवाक्प्रहारैः समारोपितः। देशस्य विविध क्षेत्रेषु श्रद्धाभावभरितस्य छठ इति सूर्यषष्ठीव्रतस्य समुल्लासो वर्तते। सूर्यषष्ठीपर्वण्यस्मिन् भगवान् सूर्यनारायणः सविशेषं पूज्यते। अत्रावसरे प्रथमेऽह्नि सूर्यास्तसमये सन्निद्युश्च सूर्योदयकाले भक्तिभावपूर्वकम् अर्घ्यदानं विधीयते।
संस्कृतेतर जनाः तु प्रवाहिवार्तानां प्रवाहमपि संगीतमेव अनुभवन्ति। सत्यमेव, संगीतोल्लेखेन स्मरामि ध्रुपदगानम्। यदि भारतीय शास्त्रीय संगीतस्य प्राचीनतम प्रकारेषु अन्यतमम्। अचिरमेव एतद्विधा संवलितः ध्रुपद समारोहः भोपाले समायोजितः, यस्मिन् नाना देशीयैः कलाकारैः सहभागः विहितः। ध्रुपदगानं भारतीय संगीतस्य प्राचीनतमेषु शास्त्रीयगानेषु महत्वपूर्णं पदं बिभर्ति। ऋग्वेदीयाभ्यः ऋग्भ्यः समुद्भूतं संगीतं सामवेदस्य ऋग्मन्त्रेषु गानेषु च स्वरलयदृशा विकासमुपागात्। तदनु परवर्तिकाले समुद्भूतासु गानपद्धतिषु ध्रुपदगानम् अन्यतमं गानं वर्तते। ध्रुपद का विकास हुआ वो अरण्य गान के रूप में हुआ। वो अरण्य गान के बाद में जो ग्रामीण गान के रूप में इसका विकास हुआ, ग्रामीण गान भी संस्कृत भाषा में था। उसके बाद में ध्रुपद का विकास हुआ है प्रबंध गान के रूप में। संस्कृत भाषा के बारे में मैं हमेशा बोलता हूँ कि वो भाषा कम्युनिकेशन के लिए नहीं बनी है, सिर्फ पराभौतिक शरीर जो हमारा है उसको समझने के लिए ये भाषा बनी है। उसी तरह ध्रुपद संगीत भी जो बना है और जो उसकी अवधारणा है, उसके गायन की जो अवधारणा है, वो हमारे शरीर की आंतरिक और बाह्य रचना जो है उसको समझने के लिए बना है। गुरु शिष्य परंपरा मुखेन ध्रुपद गान विधाम सेवमानाभ्याम तत्स पर्याय पर्याय भूताभ्याम तत्प्रचार प्रसार प्रवृत्ताभ्याम पद्मश्रिया उत्तयूतमानाभ्याम गुंदेचा बंधुभ्याम भूपालस्थे ध्रुपद संस्थाने अचिरमेव ध्रुपद गान शिरोमणि भूतयोः पंडित जिया मोहिउद्दीन डागर जिया फरीदुद्दीन डागरयोः स्मृतौ त्रिदिवसीयः स्मरणाख्यः ध्रुपद समारोहः समायोज्यत। अत्र समारोहे एतद्देशीयैः वैदेशिकैश्च द्वात्रिंशत् कलाकारैः ध्रुपद प्रस्तुतयः स्तुताः। हमारे उस्ताद के जितने शागिर्द हैं और उनके शागिर्द हैं वो सब एक साथ मिल बैठे और गाना बजाना हो, विचार विमर्श हो, बातचीत हो, हम अपने जो अनुभव है वो एक दूसरे के साथ साझा करें। स्वर रागयोर विशुद्धिः ध्रुपदस्य संगीतं ध्यानगम आध्यात्मिकं च वितनुते। एतदेव कारणं यत् न केवलं भारतीयाः प्रत्युत वैदेशिका अपि अध्यात्मस्य शाश्वत मन्दमानन्दमन्वेष्टुं ध्रुपदं प्रत्याकृष्टाः सन्तः निखिलमपि जीवनं ध्रुपदाराधनाय सर्वात्मना समर्पयन्ति। I had this doubt. Should I go study meditation in an ashram or should I just go study music? And when I came to Drupad Sanstan, then I didn't have to choose anymore because both were here together. So it's a scientific thing. It's not only a question of emotion. We can go beyond emotions and even get to that place where there is a complete void, which is, you know, Vedanta Advaita and Tantra and all of these traditions, you talk about what is beyond the beyond. ध्रुपदस्य इदं प्राचीनतमं शास्त्रीयं संगीतं पोषयितुं अग्रेसारयितुं चायं प्रणम्यः प्रयासः। छायांकनकारेण संतोष सेजकरेण सह अहं सत्यप्रिया भोपालतः। सम्प्रति त्रिज्या नामधेय प्रभागक्रमः। ज्ञापनीयाः दर्शकाः यत् अद्य केन विदुषा सह संवादः वर्तते। दर्शकाः येन सह अद्य संवादः प्रस्तूयते सः संस्कृत पंडितः, व्याकरण मर्मज्ञः, भाषाविद्, शिक्षकश्च वर्तते। एष हि ब्राजीलस्य रियो डी जेनेरियोस्थ सर्वेंटिस संस्थानस्य निदेशकः ऑस्कर पुजोलः। स्पेन देशे लब्ध जन्मा डॉक्टर ऑस्कर पुजोल वर्यः भारतीय दर्शनेन संस्कृत्या च भूरि प्रभावितः सन् स्नातकोपाधिं विद्यावारिधिं चापि
बनारस हिंदू विश्वविद्यालयात् संस्कृतम् अधीत्य समर्जयत्। ऑस्कर पुजोल वर्येण सकल विद्यानां राजधान्यां काश्यां पारंपरिक रीत्या महर्षि पाणिनेः पतंजलेश्च ग्रंथाः उपनिषदश्च समधीताः। तदनु पाश्चात्यध्येतॄणां कृते नैकग्रंथानां प्रणयनम् अनुवादं च अकरोत्। We welcome you, sir. Namaskar. Namaskar. At the very outset, we would like to know that what attracted you towards India and especially Sanskrit? I should say that it was a woman who attracted me to India. My wife, because she wanted to visit India and I came with her here. And then it was India that attracted me to Sanskrit, because after coming to India and seeing, you know, Indian civilization, and especially coming in touch with a book called Bhagavad Gita, I was so impressed that I decided to come back to my country, start learning Sanskrit. And after I had the opportunity to come here on a Spanish scholarship, and I was very fortunate, you know, and my wife accompanied me. She was doing Bharatanatyam and she became a dancer. We were very happy because we could stay 16 years in Banaras Hindu University, and I could learn the feet of great pandits there. No, I remember how impressed I was with pandits like Dr. Baghi Shastri. He was my first teacher there. I studied with him many years. I discovered, you know, that Sanskrit was not only, as we suppose in the West, a dead language, but a living energy, and he is an extraordinary teacher. I did my PhD on a Sanskrit manuscript from Bengal. It's a manuscript on Sanskrit grammar called Tantra Pradipa. And I did this with Shri Narayan Mishra, he's no longer here. And I met so many interesting people like Shri Vidyanivas Mishra. How close are Sanskrit and other European languages? Well, as it is well known, and the encounter between the West and Sanskrit was so important because it changed the history of Western linguistics, of Western understanding of languages. Because out of this encounter, it was realized that all the European languages, except few, like the Basque language spoken in Spain, the Finnish language spoken in Finland, the Hungarian language spoken in Hungary, all the other European languages, all the languages spoken in Russia, spoken also in Iran, spoken in the all Soviet republics like Uzbekistan and Tajikistan, all these languages and all the languages of North Indian had a common descent from what we now say Indo-European. And so that was an astonishing discovery. Which is the closest European language according to you? Well, the closest European language to Sanskrit, as is well known, is Lithuanian. And in general, all Slavonic languages, say Russian, Polish, Bulgarian, and Baltic languages like Lithuanian and Latvian, are the closest language to Sanskrit. Well, there is still one language which is closer to Sanskrit, which is also an old language, which is Avestan. Eh? And Iranian is also quite close. But Avestan is very close to the Sanskrit that was used in the Rig Veda, almost the same language, only phonetic differences are there. For the benefit of our viewers, can you just illustrate some similarities between European language and Sanskrit language? Oh, yes. There are many of them, no? For instance, navy, from related to ships. You say nava, which is now, which is a ship. You can say, this is very interesting, you say thermos, right? Thermos, something to keep things hot. This is the same word like gharma. In Sanskrit is gharma, for heat. For heat. Mouse, no? Which in Sanskrit is mushika. And this is very interesting because it comes from a root which is mush, which means to steal, okay? Because mouses steal, so you see it's the same. The examples are so many that we cannot just but suspect that they both have a common origin, no? This is diente in Spanish, it's danta. Danta. And sarpa we say serpiente, okay? And like this we could continue. We say in my own language, which is Catalan, this is nas. Nasica. Nasica and NASA also, no?
and so on. No, so we could. So we can find so much similarities between the European and European, Sanskrit language. Yeah. What are the main features of Sanskrit dictionaries which you are working on? Well, I am now about to finish a Sanskrit-Spanish dictionary, which is going to have more than 62,000 words, including compounds. No, this is a new version of an older dictionary which already published about more than 12 years ago, which was a Sanskrit-Catalan. First time that this is being done is to put for each word both the etymology according to Western linguistics, according to historical philology and comparative philology, and the etymology of the words according to the Bhyutpatti given by Panini in his Ashtadhyayi and the commentaries. No, you have also giving the type of compound, when a compound, if it is a Tatpurusha, if it is a Bahuvrihi, if it is a Karmadharaya, you have also notations for that to help the student to understand the structure of a compound word given in the dictionary. We would like to know that how much interested are the people of Brazil in learning of Sanskrit? Well, wherever you go, you will find people interested in learning Sanskrit. And that is the most amazing thing, no? Because even it is a minority language, it has become a global language. Actually, I have been giving Sanskrit courses at the State University of Rio de Janeiro. I've been also asked to give next year Sanskrit courses at the Federal University of Rio de Janeiro. But I mean to say that you go to Rio de Janeiro, you find people interested in Sanskrit. Of course, you must not think that you have thousands of people interested. Thank you, sir. गाता रहे मेरा दिल तू ही मेरी मंजिल हो गानपरायणे जाने हम यत समागतः परिधि प्रभागः त्वदीयं गीतमिदं नहि त्वं माम इत्याख्यम उपप्रभागं सूचयति सम्यक् अवहितं त्वया हिंदी बांग्ला चलचित्राणां संगीतकारः गायकश्च सचिन देव बर्मनः लोकानां हृन् मंदिरेषु विराजमानः अत्र विषयभूतोऽस्ति अद्य पिया तो से नैना लागे रे नैना लागे रे गाइड आराधना प्रभृति चलचित्राणां नैकानि एवं विधानि गीतानि नूनमेव विस्मारयितुं न शक्नुमः वयम् एवं विधानि च गीतानि स्वीय सुमधुर संगीत संकल्पनया यया अमरत्वम् आपादितानि स आसीत् सचिनदेव बर्मनः भारतीय चलचित्राणां सुवर्णयुगे शास्त्रीय संगीत लोक संगीतयोः सुललित संगमेन सहैव श्रवण सौख्यकारी संगीत संकल्पनाभिः संगीतानुरागिणां चेतोहर वंशीधर इवासीत् सचिन देव बर्मनः काहे को रोए चाहे जो होए सफल होगी तेरी आराधना काहे को रोए त्रिपुरायाः राजकुले लब्धजन्मनः सचिन देवस्य संगीत साधनायै तावत् बंग क्षेत्रीयाणि पूर्वोत्तर क्षेत्रीयाणि च लोक गीतान्येव मूलाधार रूपाणि तेरे दल माला बनके पड़ी मुस्कान रे तू मेरे साथ रे वस्तुतः लोक संगीत विधायाः आकलन सिद्धिरेव तस्य असाधारणत्व प्रख्यापिनी होठों में ऐसी बात में दबा के चली आई खुल जाए वो ही बात तो दुहाई है दुहाई होठों में ऐसी बात में दबा के चली आई
खुल जाए वो ही बात तो दुहाई है दुहाई। हारे हाँ बात जिसमें प्यार तो है जहर भी है हाय। माया नगर्याम मुंबई यहाँ भौतिकता प्राधान्यम अवेक्ष्य विषर्णमानः कलकत्ता नगरे च प्रत्यावर्तनाय कटिबद्धः सचिन दाह स्वकीये दैदिप्यमान संगीत साधनावधौ निखिलैरपि लब्ध प्रतिष्ठ गायकैः सह सम्भूय चिरावधये चित्त संदोहनीम संगीत कला देवीम समाराधितवान। हमने तो जब कलियां मानी कांटों का हार मिला। एकतः आशा भोसले किशोर कुमारयोः गान प्रतिभा माधुर्य शिखरम अभ्युन्नेतुं प्रमुख सोपानुभूतः सचिन देवः गुलजार कृते आद्य संगीतावसर प्रदायकोऽपि प्रकीर्त्यते। चुप जाऊंगी रात ही में मोहे पी का संग दे दे मोरा गोरा अंग ले ले मोहे शाम रंग दे दे। स्वाभिमानित्वं कर्तव्यनिष्ठा च सचिन देवस्य गुण विभूषणे हिंदी चलचित्र जगति सचिनदेव संगीत समलंकृतानि सकलान्यपि चलचित्राणि नूनं कालातीतानि सिद्धानि। लुटे कोई मन का नगर बन के मेरा साथी कौन है वो अपनों में कभी ऐसा कहीं होता है ये तो बड़ा धोखा है। लुटे कोई मन का नगर बन के मेरा साथी बरमंदा इति नामना लोकप्रियताधिरूढस्य सचिनदेव बर्मनस्य संगीत माधुरी सर्वदैव संगीत कलोपासकानां आकुलितांतः कर्णेभ्यः मंद सुगंधी पवनमिव प्रशमनकरी सेत्स्यति। सत्यमिदं सचिनदा संगीत माधुरी चिरमाधुरी। सत्यमिदं सचिनदा संगीत माधुरी चिरमाधुरी। वार्तावली पक्षतः अस्मै महते संगीतकाराय विनम्रो अयम् स्मरणांजलि। सुपार मैं मन मार हुई सुपार ओ मेरे माधे अब की बार ले चल पार मेरे साजन है उस पार। सचिन देव बर्मनः चिराय लोकैः स्मर्यते। दर्शकाः अपि स्मर्यते भवद्भिः अस्य सप्ताहस्य स्पर्धा गीतम्। गीतस्य अस्य गेयतानुकूल मौलिकानुवादः नवंबर मासस्य सप्तम दिनांकं यावत् अस्मभ्यं प्रेषणीयः। अस्य गीतस्य गेयतानुकूल संस्कृतानुवाद प्रेषणाय अन्तिमः अवधिस्तु आसन्नप्रायः एव। दर्शकाः तर्हि शीघ्रातिशीघ्रं प्रेषयन्तु स्वकीयान् अनुवादान्। वार्तावल्यां च सम्प्रति उपस्थिता अस्ति अस्माकं प्रियदर्शकानां पत्रचर्चा वेला। कर्णाटकतः वार्ता वार्तावली इति कार्यक्रमद्वयस्य नियमितो दर्शकः सुजैन्द्र वसिष्ठो निवेदयति यत् संस्कृत कार्यक्रमयोः प्रादेशिकोऽपि वार्ताः अवश्यमेव योजनीयाः। युष्माकं दूरदर्शन वाहिनी वीक्षकः सुजैन्द्र वसिष्ठः। धन्यवादः महोदय। अमर राउतः सामोदं सूचयति यत् वार्तावल्याः प्रभागानां गणितीय नाम संकल्पना मह्यम् अतितरां रोचते। डीडी न्यूज वाहिनीतः प्रसार्यमाण विविध रंजक कार्यक्रमेषु वार्तावली विशेषेण असाधारणी राजते। तदर्थं च सर्वोपि वार्तावली गणः अभिनंदनीयः। धन्यवाद महोदय। वयं तदर्थं प्रयतिष्यामहे महोदय। भो दर्शकाः वार्तावली विषयकान् स्वीयानुभवान् ख्यापयितुं धन्यवादाः। भविष्येऽपि पत्रक्रमोऽयम् एवमेव प्रवर्तेत। भो दर्शकाः कालो हि साम्प्रतिकः सूर्योपासना परः। सूर्य षष्ठी व्रतकालो ह्ययम्। तर्हि भवन्तु भवन्तः कालेऽस्मिन् सूर्योपासकाः। संतिष्ठन्तां च निरामयाः इति कामयमानाः।
प्रयामो वयम् आगामी सप्ताहे पुनरागमनाय नमो नमः Shadow.